सन्न्यस्तं मया। ॐ भुवः सन्न्यस्तं मया। ॐ स्वः सन्न्यस्तं मया। ॐ भूर्भुवस्वः सन्न्यस्तं मया। The way we take oath, he has taken his oath for sannyasa. The way we put our పాత్రంలో సకలవాద్యం వస్త్రాలు ఇచ్చేస్తున్నారు. సకలవాద్యం. ఆ వస్త్రాల్ని ధరించుకొని ఆయన మీదకి వస్తారు. इन्द्रहस्ते यथा वज्रं शूलं हस्ते हरस्य च विष्णुहस्ते यथा चक्रं तथा दण्डो भवाद्य मे। రెండు చేతులతో తీసుకోండి, తీసుకోండి. హర హర శంకర. జయ జయ శంకర కాంచీ శంకర. కామకోటి శంకర. కాంచీ శంకర. కామకోటి శంకర. జయ జయ శంకర. హర హర శంకర. జయ జయ శంకర. హర హర శంకర కర. కాంచీ శంకర. కామకోటి శంకర. జయ జయ శంకర. హర హర శంకర. జయ జయ శంకర. హర దివ్య సందేశము. అందరూ దూరం నుంచి దీని మనస్సులో మనమందరము సంకల్పంతో ప్రార్థించాలి. His Holiness is doing Abhisheka with Shanka to the Salagrama. சங்கால சாலக்கிராமத்துக்கு பெரியவா அபிஷேகம் பண்ணிட்டு இருக்கா. இளைய சுவாமிகள் வாளுடைய தலையில அந்த சங்கத்தை பிரதிஷ்டை பண்ணி, அந்த சால கிராமத்தை பிரதிஷ்டை பண்ணி, சாந்தி பாட் அர்யமா. எல்லா வைதிகாலும் சேர்ந்து சொல்லுங்க. ப்ரஹஸ்பதி. தன்னோ விஷ்ணுருக்ரமः நமோ பிரம்மணே. नमस्ते वायो. त्वमेव प्रत्यक्षं ब्रह्मासि. त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि। कृतं वदिष्यामि, सत्यं वदिष्यामि। धर्मस्य संरक्षणार्थं श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करमिति अभिप्रायस्य कार्यरूपेण निर्वहणार्थम् अनेक शुकस्य गीतं श्रूयते। अनेक धार्मिक सामाजिक।